अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे एकोनषष्टितमः सर्गः। एतदाख्याय तत्सर्वम् हनुमान् मारुतात्मजः भूयः समुपचक्राम वचनं वक्तुमुत्तरम्। सफलो राघवोद्योगः सुग्रीवस्य च सम्भ्रमः। शीलमासाद्य सीताया मम च प्रवणं मनः। आर्याया सदृशं शीलं सीतया प्लवगर्षभाः। तपसा धारयो लोकान् क्रुद्धो वा निर्दहेदपि। सर्वतादिप्रवृद्धोऽसौ रावणो राक्षसाधिपः। तस्य तां स्पृशतो गात्रं तपसा न विनाशितं। न तदग्निशिखा कुर्यात् संस्पृष्टा पाणिना सती। जनकस्यात्मजा कुर्यात् यत्क्रोधकलुषीकृता। जाम्बवत् प्रमुखान् सर्वान् अनुज्ञाप्य महाहरिन्। अस्मिन्नेवं गते कार्ये भवतां च निवेदिते। न्याय्यं स्म सह वैदेह्या द्रष्टुं तौ पार्थिवतात्मजौ। अहमेकोऽपि पर्याप्तः स राक्षसगणां पुरीं। तां लङ्कां तरसा हन्तुं रावणं च महाबलम्। किं पुनः सहितो वीरैर्बलभिद्विकृतात्मभिः। कृतास्तैः प्लवगैः शूरैर्भवद्भिर्विजयैषिभिः। अहं तु रावणं युद्धे ससैन्यं सपुरःसरम्। सह पुत्रं वदिष्यामि सहोदरयुतं युधि। ब्रह्मामैन्द्रं च रौद्रं च वायुव्यं च वारुणं तदा। यदि सक्रजितोऽस्त्राणि दुर्निरीक्षाणि संयुगे। तान्यहं वदमिष्यामि निहनिष्यामि राक्षसान्। भवतामभ्यनुज्ञातो विक्रमो मेरुनद्धितम्। मया तुला विसृष्टा हि शैलवृष्टिर्निरन्तरा। देवनपि रणे हन्यात् किं पुनस्तान् निशाचरान्। सागरोऽप्यति याद्वेलां मन्दर प्रचलेदपि। न जाम्बवन्तं समरे कम्पयेदरिवाहिनी। सर्वरक्षाससङ्घानां राक्षसा ये च पूर्वकाः। अलमेको विनाशाय वीरो वालिसुतः कपिः। पवनस्योरुवेगेन नीलस्य च महात्मनः। मन्दरोऽप्यवसीर्येत किं पुनर्युधि राक्षसाः। स देवासुरयक्षेषु गन्धर्वोरगपक्षिषु। मैन्धस्य प्रतियोद्धारं संसतद्विविधस्वव्या। अस्विपुत्रौ महाभागौ एतौ प्लवगसत्तमौ। एतयो प्रतियोद्धारं न पश्यामि रणाजिरे। पितामहवरोत्सेकात् परमं दर्पमास्तितौ। अमृतप्राशिनावेतौ सर्ववानरसत्तमौ। अश्विनोर्मननार्थं हि सर्वलोकपितामहः। सर्वावध्यत्वमुतुलम् अनयोत्तत्त्वान् पुरा। वरोत्सेकेन मुक्तौ च प्रमच्च मह्यतीं चुमाम्। सुराणाममृतं वीरौ पीतवन्तौ प्लवङ्गमौ। एतवेव हि संक्रुद्धौ सवाजिरदकुञ्जराम्। लङ्कां नाशयितुं शक्तौ सर्वे तिष्ठन्तु वानराः। मयैव निहता लङ्का दग्धा भस्मीकृता पुनः। राजमार्गेषु सर्वत्र नाम विस्रावितं मया। जयत्यतिबलो रामो लक्ष्मणश्च महाबलः। राजा जयति सुग्रीवो राघवेणाभिपालितः। अहं कोसलराजस्य दासपवनसम्भवः। हनुमानिति सर्वत्र नाम विस्रावितं मया।
अशोकवनिका मध्ये रावणस्य दुरात्मनः अधस्ताचिंसुपावृक्षे साध्वी करुणमास्थिता राक्षसीभिः परिवृता शोकसन्तापकर्षिता मेघलेका परिवृता चन्द्रलेकेव निष्प्रभा अचिन्तयन्ती वैदेही रावणं बलदर्पितं पतिव्रता च शुश्रोणी अवष्टब्धा च जानकी अनुरक्ता हि वैदेही रामं सर्वात्मना शुभा अनन्यचित्ता रामे च पौलोमीव पुरन्धरे तदेकवत्सां संहिता राजोद्वस्ता तदैव च शोकसन्ताप्तदीनाङ्गी सीता भर्तृहिते रता सा मया राक्षसी मध्ये तर्ज्यमाना मुहुर्मुहुः राक्षसीभिर्वरूपाभिर्दृष्टा हि प्रमदावने एकवेणीधरा दीना भर्तृचिन्तापरायणा अधः शय्या विवर्णाङ्गी पद्मिनीव हिमागमे रावणाद्विनिवृत्तार्था मत्तव्यकृतनिश्चया कदञ्चिन्मृगसाभाक्षी विश्वासमुपपादिता ततः सम्भाषिता चैव सर्वमर्धं च दर्शिता रामसुग्रीवसख्यं च श्रुत्वा प्रीतिमुपागता नियतः समुदाचारर्भक्तिर्भर्तरि चोत्तमा यन्न हन्ति दशग्रीवं समहात्मा कृतास्गसं निमित्तमात्रं रामस्तु वदे तस्य भविष्यति सा प्रकृत्येव तन्वङ्गी तद्वियोगाच्च कर्षिता प्रतिवत्पाटशीलस्य विद्येव तनुतां गता एवमास्ते महाभागा सीता शोकपरायणा यदत्र प्रतिकर्तव्यं तत्सर्वमुपपद्यताम् इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 19षष्टितमः सर्गः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे षष्टितमः सर्गः। तस्य तद्वचनं श्रुत्वा वालिसूनूरभाषत अयुक्तं तु विना देवीं दृष्टवद्भिश्च वानराः समीपं गन्तुमस्माभिर्राघवस्य महात्मनः दृष्टा देवी न चानीता इति तत्र निवेदनम् अयुक्तमिव पश्यामि भवद्भिख्यातविक्रमैः न हि न प्लवने कश्चित् नापि कश्चित् पराक्रमे तुल्यः सामरदैत्येषु लोकेषु हरिसत्तमाः तेष्वं हतवीरेषु राक्षसेषु हनुमता किमन्यदत्र कर्तव्यं गृहीत्वा यामजानकीम् तमेवं कृतसङ्कल्पं जाम्बवान् हरिसत्तमः उवाच परमप्रीतो वाक्यमर्धवदर्थवित् न तावदेषामतिरक्षमाणो यथा भवान् पश्यति राजपुत्रा यथा तु रामस्य मतिर्निविष्टास्तथा भवान् पश्यतु कार्यसिद्धिम् इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे षष्टितमः सर्गः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे एकषष्टितमः सर्गः। ततो जाम्बवतो वाक्यम् अगृह्णन्तवनौकसः अंगद प्रमुखा वीरा हनुमान् च महाकपिः प्रीतिमन्तस्ततः सर्वे वायुपुत्र पुरःसराः महीन्द्राद्रिं परित्यज्य पुप्लुवः प्लुवकर्षभाः
మేరుమందర శంకాసా మత్తా ఇవ మహాగజాః చాదయంత ఇవాకాశం మహాకాయా మహాబలాః సబాధ్యమానం భూతైస్తమాత్మవంతం మహాబలం హనుమంతం మహావేగం వహంత ఇవ దృష్టిభిః రాఘవే చాద్ద నిర్వృత్తిం కర్తుం చ పరమం యశః సమాదాయ సమృద్ధాత్తా కర్మ సిద్ధిభిరున్నతాః ప్రియాఖ్యానోన్ముఖా సర్వే సర్వే యుద్ధావినందినః సర్వే రామ ప్రతీకారే నిశ్చితార్థమనస్వినః ప్లవమానాక్కమాప్లుత్య తతస్తే కాననౌకసః నందనోపమమాసేధుర్వనం ధ్రుమలతాయుతం యత్మంతధువనం నామ సుగ్రీవస్యాభిరక్షితం అదృశ్యం సర్వభూతానాం సర్వభూతమనోహరం యద్రక్షతి మహావీర్యः సదా దదిముఖః కపిః మాతులః కపిముఖ్యస్య సుగ్రీవస్య మహాత్మనః ते तद्वनमुपागम्य बभूव परमोत्कटाः वानरा वानरेन्द्रस्य मनः कान्तममं महत् ततस्ते वानरा हृष्टा दृष्ट्वा मधुवनं महत् कुमारमभ्ययाचन्त मधुनी मधुपिङ्गळाः तत्कुमारस्तान् वृद्धान् जाम्बवत् प्रमुखान् कपीन् अनुमान्य ददौ तेषां निसर्धं मधुभक्षणे ततश्चानुमताः सर्वे सम्प्रहृष्टा वनौकसः मुदिता प्रेरिताश्चापि नृत्यन्तो भवंस्ततः गायन्ति केचित् प्रणमन्ति केचित् नृत्यन्ति केचित् प्रहसन्ति केचित् पतन्ति केचित् विचरन्ति केचित् प्लवन्ति केचित् प्रलपन्ति केचित् परस्परं केचिदुपाश्रयन्ते परस्परं केचिदुपाक्रमन्ते परस्परं केचिदुपब्रुवन्ते परस्परं केचिदुपारमन्ते ध्रुमाद्रुमं केचिदभिद्रवन्ते क्षितौ नगाग्रान् निपन्ति केचित् महीतलात् केचिदुदीर्णवेगा महाद्रुमाग्राण्यभिसम्पतन्ति गायन्तमन्यप्रहसन्नुपैति प्रहसन्तमन्यप्रुपरधुन्नपैति रुदन्तमन्यप्रणुधन्नुपैति नुदन्तमन्यप्रणुधन्नुपैति समाकुलं तत्कपिसैन्यमासीत् मधुप्रपान्तोत्कटः सत्त्वचेष्टं न चात्र कश्चिन्न बभूव मत्ता न चात्र कश्चिन्न बभूव तृप्तः ततो वनं तत्परिभक्ष्यमाणं द्रुमां च विध्वंसितपत्रपुष्पान् समीक्ष्य कोपाद्दधिवक्त्रनाम निवारयामास कपिंस्तान् सतैः प्रवृद्धैः परिभत्स्यमाना वनस्य गोप्ता हरिवीरवृद्धः चकार भूयो मतिमुग्रतेजा वनस्य रक्षां प्रति वानरेभ्यः उवाच कांश्चित् परुषाणि दृष्टम् असक्तमान्याञ्च तलैर्जगान समेत्य कैश्चित् कलहं चकार तदैव साम्नोपजगाम काञ्चित् सतैर्मदात् समर्पिवार्यवाक्यैर्बलाच्च तेन प्रतिवार्यमाणैः प्रदर्शितस्यक्तभयैः समेत्य प्रकृष्यते चाप्यनवेक्ष्य दोषम् न कैस्तु धम्तो दशनैर्दशन्तस्तलैश्च पादैश्च समापयन्तः मदात् कपिं तं कपि यः समग्रा महावनं निर्विषयं च चक्रुः इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 61तमः सर्गः।